नवग्रहस्तोत्रम् ओ जपाकुसुमसङ्कासं कास्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् दधि क्षीरार्णवसमुद्भवम् नमामि शशिनं सोमं शम्भोर्मकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं मङ्गलं प्रणमाम्यहम् प्रियङ्गुकालिकाश्यामं रूपेणाप्रतिमं बुधं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदिवा रात्रौ विघ्नशान्तिर्भविष्यति नरनारीनृपाणाञ्च च दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजाः पीडाः तस्कराग्निसमुद्भवाः ताः सर्वाः प्रशमं यान्ति व्यासो ब्रूतेन संशयः